तं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यामृतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्ना एकायनं द्विफलस्त्रिमूलश्चतुरसा पञ्चविधा षडात्मा सप्तत्वगस्ता विटपो नवाक्ष दश छदि द्वे खगोह्यादिवृक्ष त्वमेक एवस्य सदा प्रसूतिस्त्वं सन्निधानं त्वमनुग्रहश्च त्वन्मायया समृतचेतसस्त्वं पश्यन्ति नानाविपश्चितो ये बिभर्षिरूपाण्यवबोधात्मा क्षेमाय लोकस्य चराचरस्य सत्त्वोपपन्नानि सुखावहानि सतामभद्राणि मुमुखलानां त्वय्यम्बुजाक्षाखिलसत्त्वधाम्निं समाधिनावेशितचेतसैके त्वत्पादपोतेन महत्कृतेन कुर्वन्ति गोवत्सपदां भवाब्धिं स्वयं समुत्तीर्य सुदुस्तरद्युमन् भवार्णवं भीममदाभ्रसौहृदा भवत्पदाम्बोरुहनावमत्रते निधाय याता सदनुग्रहो भवान् ये अन्येरविन्दाक्षविमुक्तमानिनस्त्वय्यस्वभावविशुद्धबुद्धया आरुह्य कृच्छ्रेण परं पदं ततः पतन्त्यधोनादृतयुष्मदाङ्ग्रया तथा न ते माधवतावका क्वचित् भ्रश्यन्ति मार्गा त्वयि भद्रसौहृदा त्वय्याभिगुप्ता विशयन्ति निर्भया विनायकानि गपमुद्रसुप्रभो सत्त्वं विशुद्धं श्रयते भवान् स्थितौ शरीरिणां श्रेयमुपायनं वपु वेदाक्रियायोगतपस्समाधिभिस्तवार्हणं येन जनाः समीहते सत्यं न चेद्धातरिदं निजं भवेत् विज्ञानमज्ञानविदार्पमार्जनं गुणाप्रकाशेरनुमीयते भवान् प्रकाशते यस्य च येन वा गुणं न नामरूपे गुणजन्मकर्मभिः निरूपितव्ये तव तस्य साक्षिणा मनोवचोभ्यामनुमेयवर्त्मनो देवक्रियायां प्रतियन्त्यथापि शृण्वन् गृणं संस्मरयंश्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते क्रियासु यस्त्वच्चरणारविन्दयो द्रक्ष्याम्यगान्धं च तवानुकम्पितं न ते भवस्येष भवस्य कारणं विना विनोदं तर्कयामहे भवो निरोधस्थितिराप्यविद्यया कृताय तस्मै अभयाश्रयात्मने मत्स्यश्व
कच्छपनृसिंहवराहहंस राजन्यविप्रविबुधेषु कृतावतार त्वं पासि नस्त्रिभुवनं च यथाधुनेश भारं भुवो हरयदुत्तमवन्दनं ते दृष्ट्याम्बतिर्कोक्षिगता परपुमान् अंशेन साक्षात् भगवान् भवाय नमो बुद्धयं भोजपतिर्मुमुर्ष गोप्ताय यदूनां भविता तवात्मज हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. Thank you very much. Hare Krishna.